हरिः ओम्। सुप्रभातं, नमांसि। स्वस्ति सर्वेभ्यः। 26.2 अब्दे जून् मासस्य चतुर्थः दिनाङ्कः, कलियुगाब्दः 128.5 श्रीपराभव नाम संवत्सरः, उत्तरायणं, ग्रीष्मऋतुः, ज्येष्ठः मासः, सौरमानरीत्या वृषभमासस्य एकविंशं दिनं, कृष्णपक्षः, तिथिः चतुर्थी, वासरः बृहस्पतिवासरः, नक्षत्रम् उत्तराषाढा, योगः शुक्लः, करणं भवः, तदुपरि बालवः। कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषामायुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायीनि भवन्तु। सत्सङ्गप्राप्तिरस्तु। सर्वे देशसेवासन्नद्धाः, दीनानुकम्पायुक्ताः, दानशीलाः, धार्मिकाश्च सन्तु। शुभदिनम् इति गीर्वाणी।